आभारत मम ग्रामः अस्ति अष्टादश वर्णजनाः मम बान्धवाः सन्ति निम्नकुलः उच्चकुलः निम्नजातिः उच्चजातिः सर्वं विस्मरन्तु मृदानि किं त्वं जानसि नवभारत शिल्पी सरदार वल्लभभाई पटेल स्वराज्यस्य घोषणा अकरोत् भारतस्य एकतायाः सूत्रधारः योगपुरुषः इति समग्रे विश्वे सः प्रसिद्धः तस्य दृढ़स्वभावेन निर्णयशक्तया च अद्य अपि सः जनमानसे सम्मानितः अस्ति पूर्वं सरदार तस्य अद्वितीयशूरवीरतया ज्वलन्ति देशभक्तया च खेड़ा सत्याग्रह रोलर नियम विरोधः बोलशत बाटोली सत्याग्रह आदयः मध्ये महत्वपूर्ण योगदानम् अकरोत् आम आदित्य आंग्लाः देशत्यागं कुर्वन्ति एव तस्मात् पूर्वं सरदारस्य योजना आसीत् यत् भारतीय संविधानस्य निर्माणेन सह अन्तिम राजनैतिक सर्वकारः अपि भवेत् तदा सः अन्तिम सर्वकारस्य सूचना प्रसारण अध्यक्षता प्राप्नोत् भारतस्य विभाजन प्रक्रियायै विभाजन समित्यायाः अध्यक्षः लॉर्ड माउंटबेटन आसीत् सरदारः अपि इत्यस्य सदस्य आसीत् सः उक्तवान् भारतस्य इच्छा अस्ति विभाजन अनन्तरं पाकिस्तानं भारतस्य सखराष्ट्रं भवेत् सः दृढः धीरः स्पष्टवादी व्यावहारिकः वास्तविकतावादी च न केवलं भारत स्वतंत्रता प्राप्ते समग्र भारतस्य एकीकरणे अपि तु देशस्य भविष्य निर्माणे सर्वोत्कृष्टं योगदानम् अस्य एव अस्ति लॉर्ड माउंटबेटन ग्रिड स्वतंत्रतायाः नियमेषु मुख्यनियमः लघुशासकेभ्यः उद्घोषितः आसीत् यत् ते भारते पाकिस्ताने विलीनं कर्तुं शक्नुवन्ति वा स्वराज्यं स्वतंत्रं स्थापयितुम् अर्हन्ति अनेन नियमेन अखण्ड भारतस्य स्वप्नं कठिनम् अभवत् लघुशासकेषु मध्ये कलहस्य सम्भावना आसीत् एवं भारतीयराज्यानां भारतहृदयस्य दायित्वं लोकपुरुषस्य उपरि आगतम् अखण्ड भारतस्य स्वप्नदृष्टा सरदारेण एकम् ऐतिहासिकं भाषणं कृतं लघुशासकान्